ओम श्री परमात्मने नमः। गीताभ्यासे 14-3 मम योनिर्महद्ब्रह्म प्लस 14-4 सर्वयोनिषु कौन्तेय मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम्। पदच्छेदे मम योनिः महद्ब्रह्म तस्मिन् गर्भं दधामि अहम्। सम्भवः सर्वभूतानां ततो भवति भारत। पदच्छेदे सम्भवः सर्वभूतानां ततः भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः। पदच्छेदे सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। पदच्छेदे तासां ब्रह्म महत् योनिः अहं बीजप्रदः पिता। वाक्यांशशः विश्लेषणम्। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः। भारत महद्ब्रह्म मम योनिः अहं गर्भं तस्मिन् दधामि। सम्भवः सर्वभूतानां ततः भवति। कौन्तेय याः मूर्तयः सर्वयोनिषु सम्भवन्ति महद्ब्रह्म तासां योनिः अहं बीजप्रदः पिता। याः मूर्तयः in 4a and तासां in 4b are conjunctive. Yaha murtayah tasam can be carried forward to 4c also, by which 4c to be read as aham tasam murtinam bijapradah pita. अन्वेषः शब्दाभ्यास। भारत महत् ब्रह्म मम योनिः। भारत विशेषणम्। अत्र पुल्लिङ्गं सम्बोधनम् एकवचनं। भरतस्य वंशे जातः भरतवंशीयः अयम् इति भारतः। महत् लार्ज् विशेषणम्। अत्र नपुंसकलिङ्गं प्रथम एकवचनं। ब्रह्म ब्रह्मन् नपुंसकलिङ्गं प्रथम एकवचनं। बृहन्मनिन् नकारस्य अकारे ऋतो रत्वं। The Supreme Being, regarded as impersonal and divested of all quality and action. According to the Vedantis, Brahman is both the efficient and the material cause of the visible universe, the all-pervading soul and spirit of the universe, the essence from which all created things are produced and into which they are absorbed. अस्तितावन् नित्य शुद्ध बुद्ध मुक्त स्वभावं सर्वज्ञं सर्वशक्ति समन्वितं ब्रह्म। यत् प्रयन्त्यभिसंविशन्ति तद् विजिज्ञासस्व तद् ब्रह्म इति। This is from तैत्तरीय उपनिषद। समीभूता दृष्टि त्रिभुवनोऽपि ब्रह्म मनुते। भर्तृहरि। दर्शनं तस्य लाभः स्यात् त्वं हि ब्रह्ममयो निधिः। लाभः स्याः मम अस्मत् सर्वनाम। अत्र षष्ठी एकवचनं। योनिः योनि पुल्लिङ्गं स्त्रीलिङ्गं प्रथमा एकवचनं। पुल्लिङ्गं स्त्रीलिङ्गं वा। योनिः मैस्क्युलिन् फेमिनिन्। युनि उणादि। वूम uterus, vulva, the female organ of generation. Any place of birth or origin, generating cause, spring, fountain. सा योनि सर्ववैराणां सा हि लोकस्य निर्वृतिः। जगद्योनिरयो निस्त्वम्। ये हि संस्पर्शजा मोक्षा दुःखयोने एव ते। This is from Gita 5-22. An abode, a place, repository, seat, receptacle. Tasmin aham garbham dadami. Tasmin tat sarvanama. Atra नपुंसकलिङ्गं सप्तमी एकवचनम्। अहम् अस्मत्
सर्वनाम अत्र प्रथमा एकवचनम। गर्भम गर्भ पुल्लिंगम द्वितीया एकवचनम। गर्भः गृभन् द वूम द बेरी गर्भे शोषते पुनर्गर्भे च संभवम। A fetus, embryo, act of conception, pregnancy, conception. नरपति कुलभूत्यै गर्भमाधत्त राज्ञी। दधामि धा धातोः लटि उत्तम पुरुषः एकवचनम्। धा दुधाय धारणपोषणयोः। टू वेयर टू ओबे टू वेयर टू बेयर टू सपोर्ट टू नरिश टू प्रोटेक्ट जुहोत्यादि। तृतीयगणीयः उभयपदी सकर्मकः अनिट्। सर्वभूतानां संभवः ततः भवति। सर्वभूतानां सर्वभूत विशेषणम् अत्र नपुंसकलिङ्गं षष्ठी बहुवचनं। सर्वाणि भूतानि इति सर्वभूतानि कर्मधारय। सर्वाणि सर्व सर्वनाम अत्र नपुंसकलिङ्गं प्रथमा बहुवचनं। भूतानि भूधातोः क्तविशेषणं भूत। What has become, what has come into existence, what has been created अत्र नपुंसकलिङ्गं प्रथमा बहुवचनं। संभवः संभव पुल्लिङ्गं प्रथमा एकवचनं। संभवः बर्थ प्रोडक्शन स्प्रिंगिंग अप अराइजिंग एक्सिस्टेंस। प्रियस्य सुहृदो यत्र मम तत्रैव संभवो भूयात्। मानुषीषु कथं वा स्यात् अस्य रूपस्य संभवः। अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नस्य। ततः तत् प्लस तहसील देयर फ्रॉम। भवति भूधातोः लटि प्रथमपुरुषः एकवचनं। भू सत्तायां टू एक्सिस्ट टू बिकम टू बी टू हैपन। वादि प्रथमगणीयः परस्मैपदी अकर्मकः सेट। कौन्तेय सर्वयोनिषु याः मूर्तयः संभवन्ति। कौन्तेय विशेषणम् अत्र पुल्लिङ्गं संबोधनम् एकवचनं। कुन्त्याः अयमिति कौन्तेयः। कुन्त्याः अपत्यं। सर्वयोनिषु सर्वयोनि पुल्लिङ्गं स्त्रीलिङ्गं वा सप्तमी बहुवचनं। सर्वे सर्वाः वा योनयः कर्मधारयः। याः यत् सर्वनाम अत्र स्त्रीलिङ्गं प्रथमा बहुवचनं। मूर्तयः मूर्ति स्त्रीलिङ्गं प्रथमा बहुवचनं। मूर्ति इमेज रेप्लिका। संभवन्ति संभूधातोः लटि प्रथमपुरुषः बहुवचनं। संभू प्रथमगणीयः परस्मैपदी टू अराइज टू बी बॉर्न और प्रोड्यूस। स्प्रिंग अप कथमे विभुने स्मितास्तादृशाः संभवन्ति। धर्म संस्थापनार्थाय संभवामि युगे युगे। टू बी टू बिकम टू एग्जिस्ट टू हैपन टू ऑकर टू टेक प्लेस। तासां ब्रह्म महद्योनिः। तासां तत् सर्वनाम अत्र स्त्रीलिङ्गं षष्ठी बहुवचनम्। अहं बीजप्रदः पिता। बीजप्रदः बीजप्रद विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। बीजं प्रददाति इति बीजप्रदः उपपदान्वितः द्वितीया तत्पुरुषः। बीजं बीज नपुंसकलिङ्गं द्वितीया एकवचनं। प्रददाति प्रदा धातोः लटि प्रथमपुरुषः एकवचनं। प्रदा तृतीयगणीयः उभयपदी टू ग्रांट गिव ऑफर प्रेजेंट। स्वं प्रागृहं प्रादिशित नामराय किं नाम तस्मै मनसा नराय। टू इम्पार्ट टीच एज लर्निंग। शिष्य प्रदयागमः कवयः। टू गिव अप डिलीवर टू गिव अवे इन मैरिज etc. टू पुट टू प्लेस इन प्रददाति। पिता पितृ फादर पुल्लिङ्गं प्रथमा एकवचनम्। अन्वयार्थः ओवरऑल मीनिंग। भारत ए शियोन ऑफ भारत डायनेस्टी। महत् ब्रह्म मम योनिः। द वास्ट इंटरनल यूनिवर्सल एक्सपांस ब्रह्म is my womb, mama yoni.
Tasmin aham garbham dadami. There I hold my conception. Sarvabhutanam sambhavaha tatah bhavati. All creation emanates from there. Kaunteya, a son of Kunti. Sarvayonishu yaha murtayaha sambhavanti. What all shapes and species emanate in all creativities, Sarvayonishu. Mahad Brahma Tasam Yoni. Their primary birthplace is a vast, eternal, universal expanse. Aham Bija Pradap Pita. I lay the sperms for all the shapes and species. Chando Vishleshana. Mama Yonir Mahad Brahma. Ashtakshani. Rmahat Brahma. Etesham Matraha. Eka Dve Dve. Tasmin Garbham Dadhamyaham. Ashtakshani. Dadhamya. Etesham Matraha. Eka Dve Eka. Sambhava Sarvabhutanam. Ashtakshani. Rvabhuta. Etesham Matraha. Eka Dve Dve. Tato Bhavati Bharata. Ashtakshani. Tibhara. Etesham Matraha. Eka Dve Eka. Asmin चतुर्दशाध्याये तृतीये श्लोके अनुष्टुप छन्दः सर्वयोनिषु कौन्तेय अष्टक्षाणि शुकौन्ते एतेषां मात्राः एका द्वे द्वे मूर्तयः सम्भवन्ति याः अष्टक्षाणि भवन्ति एतेषां मात्राः एका द्वे एका तासां ब्रह्म महद्योनिर् अष्टक्षाणि महद्यो एतेषां मात्राः एका द्वे द्वे अहम बीज प्रदः पिता अष्टक्षाणि प्रदप्पि एतेषां मात्राः एका द्वे एका अस्मिन् चतुर्दशाध्याये चतुर्थे श्लोके अनुष्टुप छन्दः स्वाध्यायः notes of self study. The word yoni has both meanings. One, womb. Two, any place of birth. So Mahad Brahma Mama Yoni is not to be interpreted as Mahad Brahma is my place of birth. He is Ajaha. He is not born. He is Anadihi, beginningless. Mahad Brahma Mayonihi means Mahad Brahma is my womb. But in Mahad Brahma Tasam Yonihi, the meaning of Yoni is place of birth. Mahad Brahma is the place of birth for all Murtaya, for all manifestations. The mentions Sarvabhutanam Sambhavaha Tatah Bhavati and Aham Bija Pradapita are akin to earlier mentions Bijam Mam Sarvabhutanam Vidhi Partha Sanatanam 7-10 Maya Tatamidam Sarvam Jagadavyakta Murtina 9-4 Maya Dhakshana Prakriti Suyate Sacharacharam 9-10 All these mentions. There is a subtle difference between Aham Bija Pradapita, I am the seed giver, and Bijam Mam Sarvabhutanam Vidhi, know me to be the seed of all creation. There is a subtle difference. One may rather not indulge in such tooth-picking. It should suffice to understand that he is the be-all of all creation. Rather, he is the be-all and end-all of all creation. The text can be read and downloaded from my blog post, to which links are given in the description box. Shubhamastu.